शुचं पूरयित्वा एकं द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्टौ नव दश एकादश द्वादश। शुचं पूरयित्वा तिष्ठन्। ॐ सप्तते अग्ने समिध सप्त ऋग्वा सप्त ऋषयः सप्त धाम प्रियाणि सप्त होत्रा सप्त धात्रा हिरण्य सप्त योनीराप्रणस्व कृतेन स्वाहा। अग्नये सप्तपदय इदन्न मम। ॐ पूर्णाहुति उत्तमां जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति। अदो इयं वै पूर्णाहुतिः अस्यामेव प्रतितिष्ठति। याः फले निर्याफला पुष्पायाः पुष्पिणीः बृहस्पति प्रसूदास्तानो मुञ्चन्त्वा गुंहसः स्वाहा। पूर्णाहुति मुहूर्तसममुहूर्तो अस्तु। एतस्సు मुहूर्तकाले सूर्यादीनां नवानां ग्रहाणाम् अत्यन्त आनुकूल्यता प्रसाद सिद्धिरस्तु। समुद्र अस्यामेव प्रतितिष्ठति। शञ्च मे मयश्च मे प्रियञ्च मे नु कामश्च मे कामश्च मे सोमनसश्च मे भगश्च मे द्रविणञ्च मे गन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे महश्च मे संविच्च मे ज्ञात्रञ्च मे सोच्च मे प्रतीश्च मे शिवश्च मे अमृतश्च मे जीवाश्च मे दीर्घायुष्पञ्च मे मित्रञ्च मे भयञ्च मे सुखञ्च मे शयनञ्च मे सूषा च मे सुदिनञ्च मे स्वाहा। अग्ना विष्णुभ्या इदं न मम। नमः उदासिने नमः कृष्णवक्ष्मणे नमः देवमुखाय नमः सप्तदिक्पाय नमः वैश्वानराय नमः जातवेदसे नमो नमः। प्रागादिदर्भान् विसृजेत् यज्ञेश्वराय नमः। लं हृदयदत्तात्मगन्धं मृगल्पयामि हं मागात्मपुष्पं मृगल्पयामि यं वायुसुधूपं मृगल्पयामि रं देहसत्त्वदीपं मृगल्पयामि आज्योपहारान् निवेदयामि। अच्छन्दवर्तेन वर्धिञ्जामि। यज्ञेश्वराय नमः। शेषाच्चं निवेदयामि। अमृतमस्तु अमृतवस्त्रणमस्मि। ॐ प्राणाय स्वाहा ॐ उपानाय स्वाहा ॐ यानाय स्वाहा उदानाय स्वाहा ॐ समानाय स्वाहा। आज्यपादि उत्तरदोनिताय सन्दर्भत्वात्मे ताम्बूलाय सर्वव्यारान् परिकल्पयामि। श्री साई दर्शन चारिटबल आर्गनैजेशन संस्थानां सङ्कल्पितानुसारेण स्वातन्त्र्यदिनोत्सव अङ्गत्वेन यथाशक्ति लोककल्याणार्थं सर्वासुवीक्षता सिद्ध्यर्थं सङ्कल्पानुसारेण महा अन्योन्यब्राह्मणसहायेन महागणपति धन्वन्तरि होम तत्तद्देवता होमेन भगवान् सर्वात्मक सर्वं श्री यज्ञेश्वर सुखनाथ यज्ञेश्वरार्पणमस्तु।